ओम गणपतये नमः। आज आप दिव्य एकाक्षर गणपति कवच श्रवण करने जा रहे हैं, जो कि गणेश भगवान का एक शक्तिशाली कवच है। इस कवच के पाठ करने से समस्त प्रकार की दारिद्रता दूर होती है, नकारात्मक शक्तियों का नाश होता है, शत्रुओं के ऊपर विजय की प्राप्ति होती है और हर तरह की नकारात्मक ऊर्जा से हमारी सुरक्षा होती है। रोग दोष शांत होते हैं, ग्रह बाधाओं से मुक्ति मिलती है। और कहा जाए कि इस कवच का जो व्यक्ति नित्य प्रतिदिन पाठन करता है या इस कवच को श्रवण करता है, उसके जीवन से समस्त प्रकार के कष्ट, संकट, विघ्न, विपत्ति दूर हो जाते हैं। चलिए श्रवण करते हैं एकाक्षर दिव्य गणपति कवच और भगवान गणेश की कृपा प्राप्त करते हैं। यह कवच हमने पूर्ण 3 बार आपको श्रवण कराने के लिए उपलब्ध कराया है। यह कवच कलह कलेश को समाप्त करने वाला कवच भी माना जाता है। सुनते रहिए और कृपा प्राप्त करिए। ओम एकाक्षर गणपति कवचम श्री गणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने। कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैताद्विधिवद्देव। यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम्। यास्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः। येषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालराक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमाज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति। मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः। तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्ञेयं यस्य कस्यचित्। तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः। श्रेष्ठो छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्भीजं शक्तिरोऽहङ्कारः सर्वकामार्थसिद्धये। सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ॐ रत्नाम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं। पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं। शक्त्या युक्तं गजास्यं रथुतरजठरं नागयज्ञोपवीतं। देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु बालं पातु गजाननः। नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः। मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गण
गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुह्यपूजितः गुरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुलफौ मे धूर्जटे प्रियः चरणौ दुर्जयः पातु शाङ्गं गणनायकः अमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिसो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोच्छीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योऽसुरवन्दितः आशाङ्कुशाभयकरः शर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं ग्रहं दारा पौत्रान् सखींस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तितं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित्त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् ऊर्जे लिखित्वा विधिवधारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च इति श्रीरुद्रयामले एकाक्षर गणपति कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ एकाक्षर गणपति कवचं श्री गणेशाय नमः नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश
एष लोकानुग्रहकारकः इदानीं श्रोतिमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैताद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यासि स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालराक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमाज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः श्रेष्ठो छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोऽहङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ॐ रत्नाम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पासं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं रथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु बालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजास्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुह्यपूजितः गुरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुलफौ मे धूर्जटे प्रियः चरणौ दुर्जयः पातु शाङ्गं गणनायकः अमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिसो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः
कुबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोच्छीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्यो सुरवन्दितः आशाङ्कुशाभयकरः शर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखींस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तितं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित्त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणं सर्वशत्रुक्षयकरं शरवापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् ऊर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च इति श्रीरुद्रयामले एकाक्षर गणपति कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ एकाक्षर गणपति कवचं श्री गणेशाय नमः नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैताद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यासि स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां
क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालराक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमाज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः श्रेष्ठो छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोऽहङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ॐ रत्नाम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पासं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं रथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु बालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिरुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुह्यपूजितः गुरु मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुलफौ मे धूर्जटे प्रियः चरणौ दुर्जयः पातु शाङ्गं गणनायकः अमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धिसो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिसः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोच्छीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योऽसुरवन्दितः आशाङ्कुशाभयकरः शर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं ग्रहं दारान् पौत्रान् सखींस्तथा एकदन्तो वतु श्रीमान् सर्वतो
भगवतः शङ्करात्मजः सिद्धिदं कीर्तितं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित्त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडा निवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघैः कदाचिदपि कुत्रचित् ऊर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च इति श्रीरुद्रयामले एकाक्षर गणपति कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः।